जय श्रीराम। श्री सीताराम स्तोत्रम्। अयोध्यापुरनेतारं मिथिलापुरनायिकां राघवानामलङ्कारं वैदेहानामलङ्क्रियां रघूनां कुलदीपं च नमीनां कुलदीपिकां सूर्यवंशासमुद्भूतं सोमवंशासमुद्भवां पुत्रं दशरथस्याद्यं पुत्रिका जनकभूपतेः वसिष्ठानुमताचारां शतानन्दामतानुगां कौसल्यागर्भसम्भूतं वेदिगर्भोदितां स्वयं पुण्डरीकविशालाक्ष्यं स्फुरदन्धी वरेक्षणां पुण्डरीकाविशालाक्षं स्फुरदन्धीवरेक्षणां चन्द्रकान्ताननाम्भोजं चन्द्रबिम्बोपमाननां मत्तमातङ्गगमनं मत्तहंसावधूगताम् चन्दनार्धाभुजामध्यं कुङ्कुमार्द्राकुचस्थलीं चापालङ्कृतहस्तब्जं पद्मालङ्कृतपाणिकां शरणागतगोप्तारं प्राणिपादाप्रसादिकां कालमेघानिभं रामं कार्तस्वरसमप्रभां दिव्यसिंहासनासीनं दिव्यश्राग्वास्त्रभूषणाम् अनुक्षणं कटाक्षाभ्यम् अन्योन्येक्षणकाङ्क्षिणौ अन्योन्यः सदृशाकारो त्रैलोक्यागृहदम्पती इमौ युवां प्रणम्याहं भजाम्यद्याकृतार्थताम् अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनूतां पुण्याः सम्पदः सकलार्थदाः। एवं श्रीरामचन्द्रस्य जनक्याश्च विशेषतः कृतं हनुमता पुण्यं स्तोत्रं सद्यो विमुक्तिदाम्। यः पठेत् प्रतारुत्तायः सर्वान् कामानवाप्नुयात् इति हनुमत्कृता सीतारामस्तोत्रम्। जय हनुमान, जय सीताराम, जय सियाराम। ఈ సీతారామ స్తోత్రాన్ని మనము ఏదైనా కోరుకున్నప్పుడు ఆంజనేయ స్వామి పటం ముందు కూర్చొని 11 రోజులు పారాయణం చేస్తే తప్పక సిద్ధిస్తుందని పెద్దలు చెప్తున్నారు. హనుమత్ వాక్యం.